ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 89तमः पाठः गतपाठः प्रवृत्तः, अथवा 89तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 89तमे पाठे तत्र वयं सर्वादौ गेपृग्लेपृ च इति धातुद्वयं गत्यर्थकं पठितवन्तः। ततः कम्पनार्थे अपि भवति एतद् धातुद्वयम् इति अपि तत्र उक्तं। गत्यर्थे तु भवत्येव। तदनन्तरं मेपृ रेपृ लेपृ गतौ त्रपूषलज्जायाम् इति पठितः धातुः। तत्र लिटि तावत् एत्वाभ्यासलोपार्थं त्रपधातोः एत्वाभ्यासलोपार्थं तृफलभयत्रपश्च इति सूत्रं पठितम्। येषामतः एकारः अभ्यासलोपश्च स्यात् किरीटि सेठ्धरि च इति तस्य अर्थः च दृष्टः। त्रेपे त्रेपाते त्रेपिरे इत्यादीनि उदाहरणानि च साधितानि। उदित्वा तत्र स्वरतिसूतिसूयति धूयोदितो वा इत्यनेन इडागमविकल्पः अपि तत्तल्लकारे अस्माभिः लक्षितः। ततः कपिचलने रबि लबि अभिशब्दे लबि अवस्रंसने च कभ्रुवर्णे क्लीभृ अधार्ष्ट्ये क्षीभृमते शीभृकत्थने चीभ्रि च नाम कथनार्थे चीभ्र इति धातुरपि भवति। रेभृशब्दे एते धातवः पठिताः। किञ्च ष्टभिप्रतिबन्धे इत्यपि धातुः तत्र पठितः पठ्यमानः वर्तते। अत्रत्यः विशेषः रूपाणि उक्तानि, परन्तु सैद्धान्तिकः विशेषः पठ्यमानः अस्ति। एवञ्च ऊनसप्तत्युत्तरत्रिशततमात् धातोः आरभ्य तत्र षडशीत्यधिकत्रिशततमं धातुं यावत् ष्टभिः इति धातुं यावत् रूपाणि अस्माभिः गतपाठे उक्तानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। नुम्यनुसारः इति इदित्वान् नुमि नश्चापदान्तस्य इति तस्य अनुस्वारः। अनुस्वारस्य यै परसवर्णः इति तस्य परसवर्णो मकारः। ष्टम्भ इत्येव पाठे तु प्रतिपदोक्तत्वात् उदस्थाः स्तम्भोः इति अस्यैव ग्रहणं स्यात्। पूर्वसवर्ण इति सकारस्य थकारः तस्य खरिचति चर्त्वे तकारः इत्यर्थः। अत्र यद्वक्तव्यं तद् उदस्थाः स्तम्भोः पूर्वस्य इति हल्सन्धौ प्रपञ्चितम् इति एतावान् विषयः गते पाठे अस्माभिः पठितः। अयञ्च अस्माकं क्रमे 89तमः पाठः अथवा 89तमः पाठः गतपाठः सम्पन्नः। अधुना तावत् भुवादिप्रकरणस्यास्य अस्माकं क्रमे 90तमः पाठः अग्रे भवति आरब्धः। एषः भवति आरब्धः। 90तमे पाठे अस्मिन् तत्र अग्रे पठ्यते वितस्तम्भते इति। मूले उक्तं खलु वितस्तम्भते।
कथयति सात्पदाद्योः इति षत्वनिषेधः इति भावः, तेन षत्वनिषेधो भवति। षत्वस्य प्राप्तिः भवति, परन्तु तत् अत्र न भवति इति उच्यते। इति कश्चन विशेषः। ततः आम् अग्रे कथयति नन्वेवमपि स्तम्भेः इति षत्वं कुतो न स्यात् इत्यतः आह। स्तम्भेः इत्यनेन षत्वं भवेत् खलु, पूर्वं सूत्रं पठितं खलु। कथयति मूले स्तम्भेः इति षत्वं तु न भवति। कुतः इत्यतः श्नुविधौ इति मूले पश्यन्तु। श्नुविधौ निर्दिष्टस्य सौत्रस्य एव तत्र ग्रहणात्। स्तन्भूस्कुन्भूस्कुन्भूस्कुन्भूस्कुन्भश्नुश्च इति सूत्रे निर्दिष्टस्य एव प्रतिपदोक्तस्य षत्वविधौ ग्रहणात् इति अर्थः। नाम सौत्रः धातुः स्तम्भे इत्यत्र प्रयुज्यते, न तु धातुपाठे पठितः धातुः स्तम्भे इत्यत्र पठ्यते इति भावः इत्यर्थः। एवं खलु। अतः स्तम्भेः इत्यनेन षत्वं तु अत्र नैव शङ्क्यम् इति भावः। सम्यक्। तच्च स्तम्भे इत्यस्य सूत्रार्थः अपि यदि अवलोक्यते सकृत्, तर्हि कथं षत्वं तेन प्राप्तं भवति, कथञ्च प्रकृते युक्त्या वारितम् इति उभयमपि इतोपि स्पष्टं भवति विषयः। तच्च स्तम्भे इति सूत्रं पूर्वं पठितमेव अस्ति। अग्रे कथयति नन्वेवं सति उदस्थास्तम्भोः पूर्वस्य इति पूर्वसवर्णविधावपि सौत्रस्यैव ग्रहणं स्यादित्यतः आह। तद्बीजं तु स्थास्तम्भोः इति पवर्गीयोपधपाठः। स्तम्भेः इति तवर्गीयोपधपाठः पाठश्च इति माधवः। नाम तद्बीजं नाम षत्वविधौ सौत्रस्य एव ग्रहणं भवति। सौत्रस्य एव ग्रहणं पूर्वसवर्णविधौ तु तदन्यस्यापि इत्यत्र प्रमाणम् इत्यर्थः। नाम पूर्वसवर्णविधिः यः वर्तते, एवं खलु, तत्र तु तदन्यस्यापि नाम सौत्रः यः धातुः वर्तते ततः पृथक् यः धातुः वर्तते तस्यापि तदन्यस्यापि इत्यत्र प्रमाणम् इत्यर्थः। एवं खलु। नाम स्तम्भ इत्यनेन एव तत्र ष्टभि इत्यस्यापि ग्रहणं यदि भवति स्म, तर्हि उदस्थः स्तम्भोः पूर्वस्य इत्यत्र स्तम्भ इत्येवं रीत्या धातुः कुतः पठ्यते स्म? भेदः अस्ति खलु। स्तम्भेः इत्यत्र नकारोपधत्वेन दृश्यते, उदस्थास्तम्भोः पूर्वस्य इत्यत्र मकारोपधत्वेन दृश्यते। अतः कथयति तदेव कथयति मूले। नाम षत्वं तु न भवति। कुतः श्नुविधौ निर्दिष्टस्य सौत्रस्य एव तत्र ग्रहणात्। नाम सौत्रं यद्धातुः वर्तते स्तम्भु इति गृहीतं वर्तते तदेव तत्र स्तम्भे इत्यत्र गृह्यते, स्तम्भ इति न गृह्यते। एवं खलु। तत्र बीजम् इदं कथयति तद्बीजं तु स्थास्तम्भो इति पवर्गीयोपदपाठः इति कथयति। एवं खलु। व्याख्याता तत्र कथयति षत्वविधौ सौत्रस्य एव ग्रहणं पूर्वसवर्णविधौ तु तदन्यस्यापि इत्यत्र प्रमाणम् इत्यर्थः। नाम पूर्वसवर्णविधौ तत्र भिन्नः धातुः गृहीतः, मकारोपधत्वेन गृहीतः वा न वा? यदि एकः एव धातुः सर्वत्र अभविष्यत् तर्हि तत्रापि पृथक्तया मकारोपधत्वेन पाठः न क्रियते स्म खलु, स्तम्भ इति पाठः क्रियते स्म खलु। अतः भिन्नाः धातवः एते वर्तन्ते इत्येतस्मिन् बीजं प्रमाणं पवर्गीयोपदपाठः वर्तते यः कृतः स्थास्तम्भोः पूर्वस्य इति सूत्रे तत्प्रमाणं भवति इति उच्यते। अग्रे कथयति व्याख्याता ननु पूर्वसवर्णविधौ मोपधस्य नाम मकारोपधस्य षत्वविधौ तु
नोपधस्य पाठः इत्यत्र किं प्रमाणम् इत्यतः आह माधव इति मूले कथयति। स्तम्भेः इति तवर्गीयोपधपाठश्चेति माधवः, नाम माधवाचार्यः अपि कथयति। नाम स्तम्भे इत्यत्र तवर्गीयोपधपाठः वर्तते, एवं खलु। अतः तत्र ष्टभिधातोः सन्दर्भे षत्वं वितस्तम्भते इत्यत्र न शङ्कनीयम् इति विषयः अत्र चर्चितः। कथयति पाणिनीशिष्यपरम्परा एव तत्र प्रमाणमिति भावः इति। नाम माधवाचार्यादयः एते सर्वेपि तदेव पाणिनिशिष्यपरम्परायामेव अभूवन् इति कृत्वा तेपि तद्विषयम् अङ्गीकुर्वन्ति। अतः अस्माभिरपि अङ्गीकर्तव्यमिति भावः। नाम स्तम्भे इत्यत्र तवर्गीयोपदपाठः एव वर्तते। अत्र नकारस्य पुनः अनुस्वारं कृत्वा परसवर्णत्वेन च पुनः मकारः एव लभ्यते इति कृत्वा ष्टभिधातोः एव रूपं स्तम्भेः इति सूत्रे स्तम्भधातुः अपि यः गृहीतः वर्तते सः भवति इति न शङ्कनीयम् इति भावः इत्युक्तम्। अग्रे कथयति लिटि षर्पूर्वाः खयः इति षकारस्य निवृत्तौ ष्टुत्वनिवृत्त्या तकारः शिष्यते तस्तम्भे इत्यादीनि सर्वाणि अपि रूपाणि अस्माभिः गते पाठे उक्तानि एव। ष्टभि इत्यस्य सर्वाणि रूपाणि वयम् उक्तवन्तः स्मः सकृत्। अस्तु, अग्रे कथयति टकारः औपदेशिकः इति मूले पश्यन्तु। केचिदस्य टकारः औपदेशिकः इत्याहुः। कोऽर्थः कथयति स्वाभाविकः एव टकारः न तु ष्टुत्वसम्पन्नः इत्यर्थः, तन्मते विष्टम्भते इति। तथा च कथयति षकारस्यापि स्वाभाविकत्वात् षत्वविधौ स्तम्भेः एव ग्रहणे अपि षकारो निर्बाधः इति भावः। एवं खलु। तथा चेत् तर्हि तु तत्र स्वाभाविकत्वेनैव षकारः वर्तते। अतः तथा चेत् विष्टम्भते इति रूपं भवितुम् अर्हति एव। नाम येषां मते अत्र टकारः औपदेशिकः एव वर्तते, नाम उपदेशावस्थायामेव टकारः वर्तते। नाम ये ष्टभ इत्येव धातुम् अङ्गीकुर्वन्ति, न वा? तथा चेत् तदेव षकारस्यापि स्वाभाविकत्वं भवत्येव खलु। यदि टकारः तत्र स्वाभाविकः तर्हि ष्टुत्वेन सकारस्य षत्वम् अपि स्तोः ष्टुना ष्टुः एवं सकारस्य ष्टुत्वेन पुनः षकारः लप्स्यते एव खलु। स्तोः ष्टुना ष्टुः टवर्गेण योगे सति तर्हि तस्य अपि षत्वं भविष्यत्येव खलु। अतः तेषां मते ष्टम्भ इत्येव धातुः वर्तते। तथा चेत् ष्टुत्वस्य कर्तव्यस्य अपेक्षैव नास्ति, विष्टम्भते इति रूपं लप्स्यते। अतः मतान्तरेण विष्टम्भते इति षत्वं विनापि लभ्यते। अतः विस्तम्भते विष्टम्भते इति मतभेदेन रूपद्वयमपि अस्ति इति आयातम् एतावता। सम्यक्। अग्रे कथयति टष्टम्भते तत्र एवं रूपाणि भविष्यन्ति। टष्टम्भते टष्टम्भाते टष्टम्भिरे टष्टम्भिषे टष्टम्भाते टष्टम्भिषे टष्टम्भे टष्टम्भिषे टष्टम्भे टष्टम्भिवहे टष्टम्भिमहे एवं खलु। लटि च कथं भविष्यन्ति? ष्टम्भते ष्टम्भेते ष्टम्भन्ते ष्टम्भसे ष्टम्भेते ष्टम्भध्वे ष्टम्भे ष्टम्भावहे ष्टम्भामहे। अधुना लिटि पुनः वदामि। टष्टम्भे टष्टम्भाते टष्टम्भिरे टष्टम्भिषे टष्टम्भाथे टष्टम्भित्वे टष्टम्भे टष्टम्भिवहे टष्टम्भिमहे। नाम मतान्तरेण इमानि रूपाणि उच्यमानानि सन्ति इत्यपि स्मर्तव्यं। लुटि ष्टम्भिता ष्टम्भितारु ष्टम्भितारः ष्टम्भितासे ष्टम्भितासाथे ष्टम्भिताध्वे ष्टम्भिताहे ष्टम्भितास्वहे ष्टम्भितास्महे। लृटि ष्टम्भिष्यते ष्टम्भिष्येते ष्टम्भिष्यन्ते ष्टम्भिष्यसे ष्टम्भिष्येथे ष्टम्भिष्यध्वे ष्टम्भिष्ये ष्टम्भिष्यावहे ष्टम्भिष्यामहे। लोटि ष्टम्भतां ष्टम्भेतां ष्टम्भन्तां ष्टम्भस्व ष्टम्भेत्थां ष्टम्भध्वं ष्टम्भै ष्टम्भावहै ष्टम्भामहै। लङ् अष्टम्भता अष्टम्भेताम् अष्टम्भन्त अष्टम्भथाः अष्टम्भेथाम् अष्टम्भध्वम् अष्टम्भै।
नैव अष्टम्भे अष्टम्भावहि अष्टम्भामहि लिङ् ष्टम्भेत ष्टम्भेयातां ष्टम्भेरन् ष्टम्भेथाः ष्टम्भेयाथां ष्टम्भेध्वं ष्टम्भेय ष्टम्भेवहि ष्टम्भेमहि आशीर्लिङ् ष्टम्भीशिष्ट ष्टम्भीश्रियास्तां ष्टम्भीशीरन् ष्टम्भीशिष्ठाः ष्टम्भीश्रियास्थां ष्टम्भीषीध्वं नैव ष्टम्भीषीध्वं ष्टम्भीषीय ष्टम्भीषीवहि ष्टम्भीषीमहि लुङ् अष्टम्भिष्ट अष्टम्भिषाताम् अष्टम्भिषत अष्टम्भिष्ठाः अष्टम्भिषाथाम् अष्टम्भिष्ठ्वम् अष्टम्भिषि अष्टम्भिष्वहि अष्टम्भिष्महि ततः लृङ् अष्टम्भिष्यत अष्टम्भिष्येताम् अष्टम्भिष्यत नैव अष्टम्भिष्यन्त अष्टम्भिष्यथाः अष्टम्भिष्येथाम् अष्टम्भिष्यध्वम् अष्टम्भिष्ये अष्टम्भिष्यावहि अष्टम्भिष्यामहि सम्यक् ततः अग्रे टष्टम्भ इति षर्पूर्वाः इति टकारः एव शिष्यते इति भावः इमानि रूपाणि उक्तानि अग्रे इदानीम् अग्रिमः धातुः पठनीयः वर्तते नैव परन्तु ततः पूर्वं स्कभि इत्यपि धातुः अस्ति तस्य तु रूपाणि नोक्तानि अस्ति एतावता अस्माभिः अतः तदपि स्मर्तव्यं तत्र मूले ष्टभिस्कभिप्रतिबन्धे एवं खलु रूपाणि धातवः वर्तन्ते ष्टभिः इति षडशीत्युत्तरत्रिशततमः धातुः सप्ताशीत्युत्तरत्रिशततमः धातुः भवति स्कभि तदनन्तरम् अस्माभिः अष्टाशीत्युत्तरत्रिशततमं धातुं प्रति आगन्तव्यं भविष्यति अतः अधुना तत्र स्कभि इत्यस्य रूपाणि वदामः इदित्वान्नं भविष्यति अयमपि धातुः प्रतिबन्धार्थे एव अतः तदेव स्कम्भते स्कम्भते स्कम्भेते स्कम्भन्ते स्कम्भसे स्कम्भेते स्कम्भत्वे स्कम्भे स्कम्भावहे स्कम्भामहे सम्यक् तदनन्तरं लिट् स्कम्भ स्कम्भ ए क स्कम्भ ए कुहोश्चुः च स्कम्भ ए च स्कम्भे इति भविष्यति चस्कम्भे चस्कम्भाते चस्कम्भिरे चस्कम्भिषे चस्कम्भाथे चस्कम्भित्वे चस्कम्भे चस्कम्भिवहे चस्कम्भिमहे तदनन्तरं लुट् स्कम्भिता स्कम्भितारो स्कम्भितारः स्कम्भितासे स्कम्भितासाथे स्कम्भिताध्वे स्कम्भिताहे स्कम्भितास्वहे स्कम्भितास्महे सम्यक् तदनन्तरं लृट् स्कम्भिष्यते स्कम्भिष्येते स्कम्भिष्यन्ते स्कम्भिष्यसे स्कम्भिष्येथे स्कम्भिष्यध्वे स्कम्भिष्ये स्कम्भिष्यावहे स्कम्भिष्यामहे तदनन्तरं लोट् स्कम्भतां स्कम्भेतां स्कम्भन्तां स्कम्भस्व स्कम्भेतां स्कम्भध्वं स्कम्भे स्कम्भावहि स्कम्भामहि नैव स्कम्भै स्कम्भावहै स्कम्भामहै ततः लङ् अस्कम्भत अस्कम्भेताम् अस्कम्भन्त अस्कम्भथाः अस्कम्भेथाम् अस्कम्भध्वम् अस्कम्भे अस्कम्भावहि अस्कम्भामहि लिङ् स्कम्भेत स्कम्भेयातां स्कम्भेरन् स्कम्भेथाः स्कम्भेयाथां स्कम्भेध्वं स्कम्भेय स्कम्भेवहि स्कम्भेमहि आशिलिङ् स्कम्भिशिष्ट स्कम्भिषीयास्तां स्कम्भिषीरन् स्कम्भिशिष्ठाः स्कम्भिषीयास्थां स्कम्भिषीध्वं स्कम्भिषीय स्कम्भिषीवहि स्कम्भिषीमहि तदनन्तरं लुङ् अस्कम्भिष्ट अस्कम्भिषाताम् अस्कम्भिषत अस्कम्भिष्ठाः अस्कम्भिषाथाम् अस्कम्भिष्ठ्वम् अस्कम्भिषि अस्कम्भिष्वहि अस्कम्भिष्महि ततः लृङ् अस्कम्भिष्यत अस्कम्भिष्येताम् अस्कम्भिष्यन्त अस्कम्भिष्यथाः अस्कम्भिष्येथाम् अस्कम्भिष्यध्वम् अस्कम्भिष्ये अस्कम्भिष्यावहि अस्कम्भिष्यामहि एवम् अत्र रूपाणि सम्यक् ततः अग्रे
व्याख्याता इङ्गितं करोति जभि जृभि गात्रविनामे इति मूले कथयति जभि जृभि गात्रविनामे तत्र कथयति व्याख्याता गात्रस्य विनामः वक्रभावः वक्रभावः इति अत्र विवक्षितम् अग्रे कथयति आद्यः इदित् कः ईदित् इदित् इति न ईदित् जभि इति द्वितीयः इदित् जृभि इति आद्यस्य ईदित्वं श्वीदितो निष्ठायामिति न निषेधार्थं सम्यक् निष्ठा परतः तस्य फलम् अग्रे ज्ञास्यते तत्र कश्चन विशेषः वर्तते जभि इत्यत्र नुमागमः वक्तव्यः वर्तते तदर्थं सूत्रम् अग्रे पठ्यते साप्तमिकं रधिजभोरचि इत्यस्ति तत्र रधिजभोः इत्येकं पदं भवति अचि इति च अपरं पदं भवति रधिजभोः इति षष्ठ्यन्तं षष्ठीविभक्तेः द्विवचनान्तं भवति अचि इति च सप्तम्यन्तं भवति रधिश्च जभ च रधिजभौ तयोः रधिजभोः इति विग्रहः कर्तव्यः व्याख्याता कथयति रथहिंसायामिति ष्यन्विकरणस्य चतुर्थान्तस्य इका निर्देशः नाम चतुर्थान्त नाम धकारान्तस्य निर्देशः इका कृतः वर्तते इति भावः इदितो नुम् धातोः इत्यतः नुम् इत्यनुवर्तते तदाह एतयोरिति मूले अवलोक्यताम् एतयोः नुमागमः एतयोः कयोः रधिजभोः रध् इति धातोः जभि इति च धातोः नुमागमः भवति इति अनिदित्वात् नुम् विधिः इति कथयति व्याख्याता नाम इदित् नास्ति अयं धातुः अतः नुम् विधानार्थं नाम धातुद्वयमपि इदित् नास्ति अतः नुम् विधानार्थम् अयम् अत्र आरब्धः इदं सूत्रम् आरब्धमिति भावः सम्यक् आम् तर्हि जम्भते कथयति शपि नुम् अचि इत्युक्तं खलु अचपरकत्वमपि अपेक्षितं तदा एव नुम् शपि नुम् सम्यक् आम् ततः कथं रूपाणि जम्भते जम्भेते जम्भन्ते जम्भसे जम्भेते जम्भध्वे जम्भे जम्भावहे जम्भामहे सम्यक् लिटः एकं रूपं प्रदत्तं जजम्भे मूले तस्य रूपाणि कथं जजम्भे जजम्भाते जजम्भिरे जजम्भिषे जजम्भाते जजम्भिध्वे जजम्भे जजम्भिवहे जजम्भिमहे सम्यक् लुटि जम्भिता इति वर्तते व्याख्याता कथयति जम्भितेत्यादौ इति अचपरकत्वान्ननुम् इति जम्भिता इत्यादौ इति अचपरकत्वान्ननुम् तर्हि कथं जम्भिता इति इत्यत्र नुम् श्रूयते खलु नैव अचपरकत्वान्नुम् क्षन्तव्यम् अचपरकत्वान्ननुम् इति नकारम् अहं स्वपक्षात् व्यर्थमेव योजयन्नस्मि भ्रमवशात् जम्भिता इत्यादौ इति अचपरकत्वान्नुम् सम्यक् अतः जम्भिता जम्भितारो जम्भितारः जम्भितासे जम्भिता साथे जम्भिताध्वे जम्भिताहे जम्भितास्वहे जम्भितास्महे सम्यक् एवं खलु गात्रविनामे इत्युक्तं खलु गात्रविनामश्च तत्र उक्तं वक्रभावः इति भावः अस्तु ततः अग्रे कः लकारः भवति लृट् लकारः अतः लृटि जम्भिष्यते एवं जम्भिष्यते जम्भिष्येते जम्भिष्यन्ते जम्भिष्यसे जम्भिष्येथे जम्भिष्यध्वे जम्भिष्ये जम्भिष्यावहे जम्भिष्यामहे अग्रे भवति लोट् जम्भतां जम्भेतां जम्भन्तां जम्भस्व जम्भेतां जम्भध्वं जम्भै जम्भावहै जम्भामहै एवं खलु ततः लङ् अजम्भता अजम्भेताम् अजम्भन्त अजम्भताः अजम्भेताम् अजम्भत्वम् अजम्भै नैव अजम्भे अजम्भावहि अजम्भामहि लिङ्
जम्भेत जम्भेयातां जम्भेरन् जम्भेथाः जम्भेयाथां जम्भेध्वं जम्भेय जम्भेवहि जम्भेमहि। तदनन्तरम् आशीर्लिङ्गकारः अग्रे भवति। मूले तस्य एकं नैव, सत्यं, मूले तु लुङः रूपं प्रदत्तं वर्तते। वयम् आशीर्लिङ्गः आदौ वदामः। जम्भीषीष्ट जम्भीषीयास्तां जम्भीषीरन् जम्भीषीष्ठाः जम्भीषीयास्थां जम्भीषीध्वं जम्भीषीय जम्भीषीवहि जम्भीषीमहि। इदानीं लुङः एकं रूपं मूले प्रदत्तं वर्तते। अजम्भिष्ट अन्यानि अपि रूपाणि वदामः। अजम्भिष्ट अजम्भिषाताम् अजम्भिषत अजम्भिष्ठाः अजम्भिषाथाम् अजम्भिध्वम् अजम्भिषि अजम्भिष्वहि अजम्भिष्महि। ततः लृङ्लकारः वर्तते। अजम्भिष्यत अजम्भिष्येताम् अजम्भिष्यन्त अजम्भिष्यथाः अजम्भिष्येथाम् अजम्भिष्यध्वम् अजम्भिष्ये अजम्भिष्यावहि अजम्भिष्यामहि। तदनन्तरम् अग्रे वर्तते, अग्रे किम् उच्यते? मूले दृभिधातोः विषये उच्यते, परन्तु व्याख्यात्रा तत्र उच्यते अचिकिं रब्धा जब्धं रब्धा इत्यत्र त्रिच् प्रत्ययः परतः वर्तते, एवं खलु? रभ धातुः, रधिजभो रचि रधिजभो रद्धा एवं रधधातोः रूपम् अस्ति इदं। तत्र त्रिच् प्रत्ययः परतः, तस्य इडागमः न भवति, अतः अचपरकत्वं न लभ्यते इति कृत्वा नुमागमोऽपि न भवति। अन्यथा अचि इति अभावे रन्धः इति अनिष्टं भवति स्म। एवमेव जब्धम् इत्यपि, जभिः इत्यस्मात् क्तप्रत्ययः यदि क्रियते तत्र अचपरकत्वं न भवति, जभ एतस्मात् परतः क्तप्रत्ययः अस्ति इति कृत्वा इडागमः तत्र न भवति। प्रायः यस्य विभाषा इत्यनेन इडागमनिषेधः तत्र उक्तः स्यात् इति चिन्तयामि। अतः जब्धम् इत्येव भवति, अन्यथा जम्धम् इति अनिष्टं रूपं भवति स्म। सम्यक्, अस्तु। जृभि इति धातोः रूपाणि अधुना वदामः। मूले जृम्भते जिजृम्भे इति रूपद्वयमेव प्रदत्तं वर्तते। सर्वाणि रूपाणि वदामः। आदौ लटि जृम्भते जृम्भेते जृम्भन्ते जृम्भसे जृम्भेते जृम्भध्वे जृम्भे जृम्भावहे जृम्भामहे। ततः लिट् जजृम्भे जजृम्भाते जजृम्भिरे जजृम्भिषे जजृम्भाथे जजृम्भिध्वे जजृम्भे जजृम्भिवहे जजृम्भिमहे। ततः लुट् जृम्भिता जृम्भितारो जृम्भितारः जृम्भितासे जृम्भितासाथे जृम्भितासाथे जृम्भिताहे जृम्भितास्वहे जृम्भितास्महे। लृट् जृम्भिष्यते जृम्भिष्येते जृम्भिष्यन्ते जृम्भिष्यसे जृम्भिष्येथे जृम्भिष्यद्वे जृम्भिष्ये जृम्भिष्यावहे जृम्भिष्यामहे। ततः लोट् जृम्भतां जृम्भेतां जृम्भन्तां जृम्भस्व जृम्भेतां जृम्भध्वं जृम्भै जृम्भावहि जृम्भामहि। नैव, जृम्भै जृम्भावहै जृम्भामहै। तदनन्तरं लङ् अजृम्भत अजृम्भेताम् अजृम्भन्त अजृम्भताः अजृम्भेताम् अजृम्भध्वम् अजृम्भे अजृम्भावहि अजृम्भामहि। लिङ् जृम्भेत जृम्भेयातां जृम्भेरन् जृम्भेथाः जृम्भेयातां जृम्भेध्वं जृम्भेय जृम्भेवहि जृम्भेमहि। आशीर्लिङ् जृम्भिषीष्ट जृम्भिषीयास्तां जृम्भिषीयास्तां जृम्भिषीरन् जृम्भिषीष्ठाः जृम्भिषीयास्थां जृम्भिषीध्वं जृम्भिषीय जृम्भिषीवहि जृम्भिषीमहि। लुङ् अजृम्भिष्ट अजृम्भिषाताम् अजृम्भिषत अजृम्भिष्ठाः अजृम्भिषाथाम् अजृम्भिध्वम् अजृम्भिषि अजृम्भिष्वहि अजृम्भिष्महि। लृङ् अजृम्भिष्यत अजृम्भिष्येताम् अजृम्भिष्यन्त अजृम्भिष्यथाः अजृम्भिष्येथाम् अजृम्भिष्यध्वम् अजृम्भिष्ये अजृम्भिष्यावहि अजृम्भिष्यामहि। सम्यक्। अग्रे धातुः वर्तते शल्भकत्थने। कत्थनं नाम श्लाघा प्रशंसा इति वयं जानीमः। तस्य एकं रूपं लिटः मूले प्रदत्तं वर्तते। शशल्भे अन्यानि रूपाणि वयं वदामः। लटि आदौ शल्भते शल्भेते शल्भन्ते शल्भसे शल्भेथे शल्भत्वे शल्भे शल्भावहे शल्भामहे। लिटि शशल्भे शशल्भाते शशल्भिरे शशल्भिषे शशल्भाथे शशल्भित्वे शशल्भिषे शशल्भे शशल्भिवहे शशल्भिमहे। लुट्
शल्भिता शल्भितारौ शल्भितारः शल्भितासे शल्भितासाथे शल्भिताध्वे शल्भिताहे शल्भितास्वहे शल्भितास्महे। लृट् शल्भिष्यते शल्भिष्येते शल्भिष्यन्ते शल्भिष्यसे शल्भिष्येथे शल्भिष्यध्वे शल्भिष्ये शल्भिष्यावहे शल्भिष्यामहे। लोट् शल्भतां शल्भेतां शल्भन्तां शल्भथां शल्भस्व शल्भेथां शल्भत्वं शल्भै शल्भावहै शल्भै इति किल शल्भै शल्भावहै शल्भै शल्भावहै शल्भामहै। लङ् अशल्भता अशल्भेताम् अशल्भन्ता अशल्भथाः अशल्भेताम् अशल्भत्वम् अशल्भे अशल्भावहि अशल्भामहि। लिङ् विधिलिङ्गलकार इत्यर्थः। शल्भेता शल्भेयातां शल्भेरन् शल्भेथाः शल्भेयातां शल्भेध्वं शल्भेय शल्भेवहि शल्भेमहि। आशिलिङ् शल्भिषीष्ट शल्भिषीयास्तां शल्भिषीरन् शल्भिषीष्ठाः शल्भिषीयास्थां शल्भिषीध्वं शल्भिषीय शल्भिषीय शल्भिषीवहि शल्भिषीमहि। लुम् अशल्भिष्टा अशल्भिषाताम् अशल्भिषत अशल्भिष्टाः अशल्भिषाथाम् अशल्भिष्ठुम् अशल्भिषि अशल्भिष्वहि अशल्भिष्महि। ततः लृङ् अशल्भिष्यत अशल्भिष्येताम् अशल्भिष्यन्त अशल्भिष्यथाः अशल्भिष्येथाम् अशल्भिष्यध्वम् अशल्भिष्ये अशल्भिष्यावहि अशल्भिष्यामहि। सम्यक्। तदनन्तरम् अग्रे भवति वल्भभोजने इत्यस्य खलु मूले वल्भभोजने सकर्मकः। तर्हि वल्भते वल्भेते वल्भन्ते वल्भसे वल्भेते वल्भत्वे वल्भै वल्भे वल्भावहे वल्भामहे। मूले उच्यते किं दन्त्योष्ठ्यादिः नाम वकारः वकारस्य दन्त्योष्ठं सः अत्र आदौ भवति इति भावः। अग्रे लिटः एकं रूपं मूले प्रदत्तमस्ति ववल्भे। तर्हि कथमन्यानि रूपाणि ववल्भे ववल्भाते ववल्भिरे ववल्भिषे ववल्भाते ववल्भिध्वे ववल्भे ववल्भिवहे ववल्भिमहे। लुट् वल्भिता वल्भितारो वल्भितारः वल्भितासि वल्भितास्थे वल्भितासे वल्भितासाथे वल्भिताध्वे वल्भिताहे वल्भितास्वहे वल्भितास्महे। तदनन्तरं लृट् वल्भिष्यते वल्भिष्येते वल्भिष्यन्ते वल्भिष्यसे वल्भिष्येथे वल्भिष्यध्वे वल्भिष्ये वल्भिष्यावहे वल्भिष्यामहे। लृटः अनन्तरं लोट् एवं खलु वल्भतां वल्भेतां वल्भन्तां वल्भस्व वल्भेतां वल्भध्वं वल्भै वल्भावहै वल्भामहै। लङ् अवल्भता अवल्भेताम् अवल्भत्वम् अवल्भथाः अवल्भेताम् नैव अवल्भता अवल्भेताम् अवल्भन्ता नैव पुनः अवल्भता अवल्भेताम् अवल्भन्ता अवल्भथाः अवल्भेताम् अवल्भध्वम् अवल्भे अवल्भावहि अवल्भामहि। लिङ्लकारः वल्भेत वल्भेयातां वल्भेरन् वल्भेथाः वल्भेयाथां वल्भेध्वं वल्भेय वल्भेवहि वल्भेमहि। ततः आशीर्लिङ्लकारः वल्भिषीष्ट वल्भिषीयास्तां वल्भिषीरन् वल्भिषीष्ठाः वल्भिषीयास्थां वल्भिषीध्वं वल्भिषीय वल्भिषीवहि वल्भिषीमहि। तदनन्तरं लुङ्लकारः अवल्भिष्टा अवल्भिषाताम् अवल्भिषत अवल्भिष्ठाः अवल्भिषाथाम् अवल्भिष्ठुम् अवल्भिषि अवल्भिष्वहि अवल्भिष्महि। ततः लृङ् अवल्भिष्यत अवल्भिष्येताम् अवल्भिष्यन्त अवल्भिष्यथाः अवल्भिष्येथाम् अवल्भिष्यध्वम् अवल्भिष्ये अवल्भिष्यावहि अवल्भिष्यामहि। एवं रूपाणि वल्भधातोः भवन्ति। अग्रे कः धातुः गल्मधार्ष्ट्ये गल्म इति न गल्भ इति धार्ष्ट्यार्थे अयं धातुः भवति। सम्यक्। अस्य च लटि रूपाणि भवन्ति गल्भते गल्भेते गल्भन्ते गल्भसे गल्भेते गल्भत्वे गल्भे गल्भावहे गल्भामहे। लिटि तत्र मूले तु गल्भते इति लटः एव एकं रूपं प्रदत्तं वर्तते। लिटि जगल्भे जगल्भाते जगल्भिरे जगल्भिषे जगल्भाते जगल्भिध्वे जगल्भे जगल्भिवहे जगल्भिमहे। लुटि गल्भिता गल्भितारौ गल्भितारः गल्भितासे गल्भितासाथे गल्भिताध्वे गल्भिताहे गल्भितास्वहे गल्भितास्महे।
ततः अग्रे भवति लृट् गल्भिष्यते गल्भिष्यते गल्भिष्यन्ते गल्भिष्यते गल्भिष्यते गल्भिष्यध्वे गल्भिष्ये गल्भिष्यावहे गल्भिष्यामहे। ततः लोट् गल्भतां गल्भेतां गल्भन्तां गल्भस्व गल्भेतां गल्भत्वं गल्भे गल्भावहे गल्भै गल्भावहै गल्भामहै। लङ् अगल्भत अगल्भेताम् अगल्भन्त अगल्भथाः अगल्भेताम् अगल्भत्वम् अगल्भे अगल्भावहि अगल्भामहि। लिङ् गल्भेत गल्भेयातां गल्भेरन् गल्भेताः गल्भेयाथां गल्भेत्वं गल्भेय गल्भेवै गल्भेमहि। आशीर्लिङ् गल्भिषीष्ट गल्भिषीयास्तां गल्भिषीरन् गल्भिषीष्ठाः गल्भिषीयास्थां गल्भिषीध्वं गल्भिषीय गल्भिषीवहि गल्भिषीमहि। लुङ् अगल्भिष्ट अगल्भिषाताम् अगल्भिषत अगल्भिष्ठाः अगल्भिषाथाम् अगल्भिष्ठ्वम् अगल्भिषि अगल्भिष्वहि अगल्भिष्महि। ततः अग्रे भवति लृङ् लकारः। एवं खलु? नैव लुङ् लकारः अपि अस्ति खलु? अगल्भिष्ट अगल्भिषाताम् अगल्भिषत अगल्भिष्ठाः अगल्भिषाथाम् अगल्भिष्ठ्वम् अगल्भिषि अगल्भिष्वहि अगल्भिष्महि। इदानीं लृङ् लकारः अगल्भिष्यत अगल्भिष्येताम् अगल्भिष्यत अगल्भिष्यन्त अगल्भिष्यथाः अगल्भिष्येथाम् अगल्भिष्ठ्वम् नैव अगल्भिष्यध्वम् अगल्भिष्ये अगल्भिष्यावहि अगल्भिष्यामहि। सम्यक्। अग्रे वर्तते धातुः व्याख्याता अपि इङ्गितं करोति शम्भु इति। अकारमध्यः इति मध्ये अकारः वर्तते इति भावः। श्रम्भुप्रमादे प्रमादार्थे वर्तते। तालव्यादिः दन्त्यादिश्च नाम स्रम्भु इत्यपि वर्तते अयं धातुः इति भावः। तर्हि तत्र तालव्यादित्वेन कथं रूपाणि इति चेत् श्रम्भते इति एकं रूपं दत्तं वर्तते। दन्त्यादित्वेन अपि एकं रूपं मूले प्रदत्तं वर्तते स्रम्भते। अतः अस्य रूपाणि वदामः। शम्भते शम्भेते शम्भन्ते शम्भसे शम्भेथे शम्भत्वे शम्भे शम्भावहे शम्भामहे। सम्यक्। तदनन्तरम् उदिच्च वर्तते इत्यपि स्मर्तव्यम्। उदित्वात् नाम उकारस्य इतिसंज्ञां विधाय शम्भ इत्येव अवशिष्यते। ततः लिटि षट्शम्भे षट्शम्भाते षट्शम्भिरे षट्शम्भिषे षट्शम्भाथे षट्शम्भित्वे षट्शम्भे षट्शम्भिवहे षट्शम्भिमहे। लुट् शम्भिता शम्भितारौ शम्भितारः शम्भितासे नैव शम्भिताहे शम्भितास्वहे तथा न मध्यमपुरुषे शम्भितासा कथं शम्भिताहे। अरे विस्मर्यते कथं प्रक्रिया। पुनः वदामि। शम्भिता शम्भितारौ शम्भितारः शम्भितासे एवं खलु? शम्भिताः साथे शम्भिताध्वे शम्भिताहे शम्भितास्वहे शम्भितास्महे। अधुना सम्यक् थासस्ये इति भवति खलु? अग्रे लृट् शम्भिष्यते शम्भिष्येते शम्भिष्यन्ते शम्भिष्यते शम्भिष्येथे शम्भिष्यध्वे शम्भिष्ये शम्भिष्यावहे शम्भिष्यामहे। ततः लोट् शम्भतां शम्भेतां शम्भन्तां शम्भस्व शम्भेतां शम्भत्वं शम्भै शम्भावहै शम्भामहै। ततः लङ् अशम्भत अशम्भेताम् अशम्भध्वम् अशम्भथाः अशम्भेताम् नैव पुनः वदामि। अशम्भत अशम्भेताम् अशम्भेताम् अशम्भन्त अशम्भथाः अशम्भेताम् अशम्भध्वम् अशम्भे अशम्भावहि अशम्भामहि। विधिलिङ्गकारः शम्भेत शम्भेयातां शम्भेरन् शम्भेथाः शम्भेयाथां शम्भेत्वं शम्भेय शम्भेवहि शम्भेमहि। आशीर्लिङ्गकारः शम्भिशीष्ट शम्भिषीयास्तां शम्भिषीरन् शम्भिशीष्ठाः शम्भिषीयास्तां शम्भिषीध्वं शम्भिषीय शम्भिषीवहि शम्भिषीमहि।
सम्यक्। ततः लुङ् अश्रम्भिष्ट अश्रम्भिषाताम् अश्रम्भिषत अश्रम्भिष्ठाः अश्रम्भिषाथाम् अश्रम्भिष्ठुम् अश्रम्भिषि अश्रम्भिष्वहि अश्रम्भिष्महि। लृङ् अश्रम्भिष्यत अश्रम्भिष्येताम् अश्रम्भिष्यन्त अश्रम्भिष्यथाः अश्रम्भिष्येथाम् अश्रम्भिष्यध्वम् अश्रम्भिष्ये अश्रम्भिष्यावहि अश्रम्भिष्यामहि। तदनन्तरं सकारादित्वमपि यस्य वर्तते, अर्थात् दन्त्यादित्वमपि वर्तते। अतः तथा चेत् कथं रूपाणि? स्रम्भते स्रम्भेते स्रम्भन्ते स्रम्भसे स्रम्भेते स्रम्भध्वे स्रम्भे स्रम्भावहे स्रम्भामहे। लिटि सस्रम्भे सस्रम्भाते सस्रम्भिरे सस्रम्भिषे सस्रम्भाते सस्रम्भिध्वे सस्रम्भिषे सस्रम्भे सस्रम्भिवहे सस्रम्भिमहे। ततः लुट् स्रम्भिता स्रम्भितारु स्रम्भितारः स्रम्भितासे स्रम्भितासाथे स्रम्भिताध्वे स्रम्भिताहे स्रम्भितास्वहे स्रम्भितास्महे। ततः लृट् स्रम्भिष्यते स्रम्भिष्येते स्रम्भिष्यन्ते स्रम्भिष्यसे स्रम्भिष्येथे स्रम्भिष्यध्वे स्रम्भिष्ये स्रम्भिष्यावहे स्रम्भिष्यामहे। ततः लोट् स्रम्भतां स्रम्भेतां स्रम्भन्तां स्रम्भस्व स्रम्भेथां स्रम्भध्वं स्रम्भे स्रम्भै स्रम्भावहै स्रम्भामहै। लङ् अस्रम्भत अस्रम्भेताम् अस्रम्भन्त अस्रम्भथाः अस्रम्भेथाम् अस्रम्भध्वम् अस्रम्भे अस्रम्भावहि अस्रम्भामहि। विधिलिङ्गलकारः स्रम्भेत स्रम्भेयातां स्रम्भेरन् स्रम्भेथाः स्रम्भेयातां स्रम्भेध्वं स्रम्भेय स्रम्भेवहि स्रम्भेमहि। आशीलिङ्गलकारः स्रम्भिशीष्ट स्रम्भिषीयास्तां स्रम्भिशीरन् स्रम्भिशीष्ठाः स्रम्भिषीयास्थां स्रम्भिषीध्वं स्रम्भिषीय स्रम्भिषीवहि स्रम्भिषीमहि। ततः लुङ् अस्रम्भिष्ट अस्रम्भिषाताम् अस्रम्भिषत अस्रम्भिष्ठाः अस्रम्भिषाथाम् अस्रम्भिष्ठुम् अस्रम्भिषि अस्रम्भिष्वहि अस्रम्भिष्महि। ततः लृङ् अस्रम्भिष्यत अस्रम्भिष्येताम् अस्रम्भिष्यन्त अस्रम्भिष्यथाः अस्रम्भिष्येथाम् अस्रम्भिष्यध्वम् अस्रम्भिष्ये अस्रम्भिष्यावहि अस्रम्भिष्यामहि। समीचीनम् इति अस्य धातोः रूपाणि उक्तानि। तदनन्तरम् अग्रे धातुः वर्तते, व्याख्यातापि कथयति ष्टुभुस्तम्भे इति। मूले उक्तं खलु ष्टुभुस्तम्भे कथयति शोपदेशोऽयम् इति। शोपदेशश्चेत् धात्वादेशः सः इति प्रवर्तेत खलु। अस्तु, मूले रूपं प्रदत्तं वर्तते स्तम्भते इति। ष्टुभु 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 चेत् स्तम्भते इति कथं भवति? वा न वा? अथवा आम्, ष्टुभु इति अस्ति खलु, ष्टुम्भु इति नास्ति खलु। ष्टुभुस्तम्भे, ओहो, अयम् अर्थः। अहमेव प्रमादं कुर्वन्नस्मि। ष्टुभुस्तम्भे अग्रिमे पृष्ठे स्तम्भे इत्यर्थः वर्तते। अस्तु, तर्हि धात्वादेशः सः स्तुभ इति भवति, लघुपदगुणः भवति। अतः रूपाणि अत्र कथं भवन्ति इति चेत् लटि एकं रूपं मूले प्रदत्तं वर्तते स्तोभते इति। स्तोभते स्तोभेते स्तोभन्ते स्तोभसे स्तोभेते स्तोभध्वे स्तोभे स्तोभावहे स्तोभामहे। तदनन्तरं कथयति विष्टोभते, कथयति व्याख्याता उपसर्गात् सुनोति सुवति इति षत्वं, नाम वि उपसर्गपूर्वकात् परतः। स्तुभ इत्यत्र यः सकारः वर्तते तस्य सकारस्य षकारः भवति, पुनः टकारस्य ष्टुत्वेन, तकारस्य पुनः ष्टुत्वेन टकारः लभ्यते, विष्टोभते इति रूपम् आयाति इति भावः। सम्यक्। अतः प्रकृते तदेव स्तोभते विष्टोभते विष्टोभेते विष्टोभन्ते इति वि उपसर्गपूर्वकतया रूपाणि भविष्यन्ति। लिटः एकं रूपं मूले प्रदत्तं वर्तते तुष्टुभे इति। तत्र वदामः रूपाणि तदेव स्तुभस्तुभ ए
तुस्तुभ ए षत्वं तुष्टुभ ए तुष्टुभे तुष्टुभे तुष्टुभाते तुष्टुभिरे तुष्टुभिषे तुष्टुभाते तुष्टुभिध्वे तुष्टुभे तुष्टु तुष्टुभे तुष्टुभिवहे तुष्टुभिमहे एवं रूपाणि लुटि स्तोभिता स्तोभितारो स्तोभितारः स्तोभितासे स्तोभितासाथे स्तोभिताध्वे स्तोभिताहे स्तोभितास्वहे स्तोभितास्महे ततः लृट् स्तोभिष्यते स्तोभिष्येते स्तोभिष्यन्ते स्तोभिष्यसे स्तोभिष्येते स्तोभिष्यद्वे स्तोभिष्ये स्तोभिष्यावहे स्तोभिष्यामहे ततः लोट् स्तोभतां स्तोभेतां स्तोभन्तां स्तोभस्व स्तोभेतां स्तोभत्वं स्तोभै स्तोभावहै स्तोभामहै तदनन्तरं अग्रे भवति लङ् अस्तोभता अस्तोभेताम् अस्तोभन्त अस्तोभताः अस्तोभेताम् अस्तोभत्वम् अस्तोभे अस्तोभावहि अस्तोभामहै तदनन्तरं भवति लिङ् स्तोभेत स्तोभेयातां स्तोभेरन् स्तोभेताः स्तोभेयातां स्तोभेध्वं स्तोभेय स्तोभेवहि स्तोभेमहि तदनन्तरम् आशिलिङ्लकारः भवति स्तोभिशिष्ट स्तोभिषीयास्तां स्तोभिषीरन् स्तोभिशिष्ठाः स्तोभिषीयास्तां स्तोभिषीध्वं स्तोभिषीय स्तोभिषीवहि स्तोभिषीमहि तदनन्तरं लुङ् अस्तोभिष्ट अस्तोभिषाताम् अस्तोभिषत अस्तोभिष्ठाः अस्तोभिषाताम् अस्तोभिष्ठुम् अस्तोभिषि अस्तोभिष्वहि अस्तोभिष्महि ततः लृङ् अस्तोभिष्यत अस्तोभिष्येताम् अस्तोभिष्यन्त अस्तोभिष्यथाः अस्तोभिष्येताम् अस्तोभिष्यध्वम् अस्तोभिष्ये अस्तोभिष्यावहि अस्तोभिष्यामहि सम्यक् अग्रे लिटि वि उपसर्गपूर्वकम् एकं रूपं कथयन् अस्ति लिटि न लुङि लुङि किं कथयति व्यष्टोभिष्ट कथयति व्याख्याता प्राक्सितादव्यवायेऽपि षत्वं तेन षत्वं भवति अतः व्यष्टोभिष्ट व्यष्टोभिषातां व्यष्टोभिषत व्यष्टोभिष्ठाः व्यष्टोभिषातां व्यष्टोभिष्ठुं व्यष्टोभिषि व्यष्टोभिष्वहि व्यष्टोभिष्महि एवं खलु प्राक्सितादव्यवायेऽपि इति सूत्रं पूर्वं पठितं खलु पठितं चेत् कः अस्य अर्थः तज्ज्ञेयं प्राक्सितादृण अड्व्यवाये अपि षत्वं भवति इत्युक्तं खलु सेवसित इत्यत्र सितशब्दात् प्रागे सुनोत्यादयः तेषाम् अड्व्यवायेऽपि षत्वं भवति न्यषेध न्यषेधीति इत्यादीनि शिधधातोः सन्दर्भे पठितानि इति स्मरामि न शिधधातुं स्मरामि अयं तु नाम सूत्रार्थविषयस्तु मया अन्यत्र पुस्तके दृष्ट्वा उक्तः भवतु नाम व्याख्याता कथयति तिप्र इत्यादयः स्तोभत्यन्ताः आदात्तेतो गताः सम्यक् इदानीम् अग्रे कथयति अथ परस्मैपदिनः इति कथयति परन्तु इतः आरभ्य क्व यावत् परस्मैपदिनः वक्ष्यन्ते इति नोक्तवान् खलु अनुनासिकान्ताः अग्रे आगमिष्यन्ति अथानुनासिकान्ताः तस्य किं फलम् अनुनासिकान्ताश्चित् आम् तत्र अनुनासिकान्तत्वात् परस्मैपदत्वम् अथवा आत्मनेपदत्वं भवति वा तथा नास्ति खलु पश्यामः अग्रे ज्ञास्यते परन्तु सद्यः तु अत्र इदानीम् अग्रिमः धातुः पठनीयः वर्तते गुबूरक्षणे एवं खलु अयं वर्तते 95-300तमः धातुः तत्र अथानुनासिकान्तः इति वक्ष्यति अग्रे ततः पूर्वं धातुः वर्तते आम् शुम्भभाषणे एवं खलु
त्रयस्त्रिंशदुत्तरचतुश्शततमः धातुः सः वर्तते। अधुना गुपूरक्षणे कतितः धातुः? 95-300तमः धातुः वर्तते, एवं खलु? 395। अर्थात् इतः अग्रे अस्माभिः इतोपि 38 धातवः परस्मैपदिनः एते पठनीयाः वर्तन्ते इति भावः। अस्तु, तत्र विशेषाः अपि सन्ति, सैद्धान्तिकाः सूत्राणि कानिचन वार्तिकानि च वर्तन्ते, तत्सर्वं पठनीयं वर्तते भवतु नाम। गुपूरक्षणे ऊदित् वर्तते धातुः, तदेव कथयति व्याख्याता ऊदिदयम्, एवं खलु? अतः एवम् अत्र ऊदित् फलं नाम तदेव स्वरति सूति इत्यपि पठितं खलु? अस्तु, पश्यामः। अत्र रूपेषु कश्चन विशेषः वर्तते। अत्र नाम गोपति गोपतः गोपन्ति इत्येवं रीत्या रूपाणि न भवन्ति। प्रकृते कश्चन विशेषः वर्तते, सः ज्ञेयः, तदर्थमग्रिमं सूत्रम् अत्र पठ्यते। व्याख्याता इङ्गितं करोति गुपूधूप एभ्य इति। मूले पश्यन्तु, सूत्रमस्ति गुपूधूपविच्छिप्पणिपनिभ्य आयः। गुपूश्च धूपश्च विच्छिश्च पणिश्च पनिश्च गुपूधूपविच्छिप्पणिपनयः। इतरेतरे योगदन्तसमासः भवति। गुपूधूपविच्छिप्पणिपनिभ्यः पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। आयः, आयः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। तार्तीकम् इदं सूत्रम्, अर्थात् तृतीयाध्यायस्थम् इदं सूत्रं। प्रथमे पादे 28 सूत्रं भवति। कथयति एभ्य इति। तदेव प्रकृते धातोरेकाचोहलादेः क्रियासमविहारे यङ् इत्यतः धातुः इति वचनविपरिणामेन अनुवृत्त्या आयाति। अतः एभ्यः, एभ्यः नाम एभ्यः धातुभ्यः इति भावः। कथयति एभ्यः आयप्रत्ययः स्यात् स्वार्थे इति। आयप्रत्ययः स्वार्थे भवति, सम्यक् इति विशेषः। कथयति गूपु व्याख्याता गुपू धूप विच्छि पणिपनि इत्येभ्येत्यर्थः अर्थनिर्देशाभावादाः स्वार्थे इति। नाम कस्मिन् अर्थे अयं प्रत्ययः भवति इति नोक्तं, स्वार्थे भवति। नाम धातोः स्वस्य यः अर्थः वर्तते तस्मिन् अर्थे अयं प्रत्ययः वर्तते। येषां प्रत्ययानाम् अर्थाः नोक्ताः ते स्वार्थे भवन्ति। नाम येभ्यः विहितः तेषां ये अर्थाः तस्मिन्नेव अर्थे एते प्रत्ययाः भवन्ति इति भावः। कथयति अग्रे आयप्रत्ययः अकारान्तः, अकारान्तो भवति। तत्फलं तु गोपायतं नः सुमनस्यमानः इत्यत्र गोपाय इत्यस्य धातुस्वरेण अन्तोदात्तत्वेन शबकारेण शपः अकारेण एकादेशस्य अपि एकादेश उदात्तेनोदात्तः इत्युदात्तत्वे तमित्यस्य अदुपदेशात् न तं गोपायतम् इत्यत्र तम इत्यस्य अदुपदेशात् परलसार्वधातुकत्वेन अनुदात्तस्य उदात्तानुदात्तस्य स्वरितः इति स्वरितत्वमिति बोध्यं। स्वरे विशेषः अस्ति भोः। एतानि सर्वाणि अपि सूत्राणि यानि स्वरप्रकरणस्थाने यत्र उक्तानि तानि पठितानि यदि भवन्ति, कथमत्र स्वरे विशेषो भवति इत्यपि विषयः ज्ञातः भवति। तानि च स्वरविधायकानि सूत्राणि अनुपदमेव अग्रे अस्माभिः पठिष्यन्ते। तथापि वयम् अत्र इतोपि एकवारं समन्वयनं कर्तुं यत्नं कुर्मः, अवगच्छामः। गोपायतन्न सुमनस्यमानः इति प्रयोगः, गोपायतम् इति प्रयुक्तं। कति इत्यत्र गोपाय इत्यस्य धातुस्वरेण अन्तोदात्तत्वेन
धातुस्वरेण अन्तोदात्तत्वं वर्तते, अन्तोदात्तत्वं वर्तते अकारस्य, एवं खलु। गोपाय इत्यस्य एवं कथयति, शबकारेण एकादेशस्य अपि, शप् प्रत्ययः अपि भवति खलु, शपः अकारः शबकारः एकादेशस्य अपि, एकादेश उदात्तेनोदात्तः, तर्हि अत्र एकादेशः कः प्रवृत्तः, पररूपमित्याख्यः एकादेशो वा। गोपाय आ, ततः तम् इति अस्ति खलु, गोपायतन्, गोपायतं न, तर्हि गोपायतमिति क्तान्तं वा अथवा कीदृशं रूपमिति द्रष्टव्यम्। अस्तु, एकादेश उदात्तेन उदात्तः इति उदात्तत्वे, नाम तस्य उदात्तत्वं भवति। तम् इत्यस्य, नाम तं गोपाय तम् इति यद्वर्तते, अदुपदेशात् अदुपदेशत्वं वर्तते। तर्हि परलकारसार्वधातुकत्वेन, परलकारसार्वधातुकत्वम् अत्र गोपायत्तम् एवं खलु। प्रायः अयं विषयः तत्र गोपायतु, गोपायतां, गोपायन्तु, गोपाय गोपायत्तं तत्रत्यं रूपम् अस्ति वा इति भाति। तत्र लोटि इदं रूपं वर्तते वा इति भाति। अस्तु, पश्यामः। परलकारसार्वधातुकत्वेन, नाम तम् अत्र सार्वधातुकत्वेन वर्तते इति कृत्वा, अनुदात्तस्य नाम अनुदात्तभूतः यः वर्तते अकारः, नैव, सः न, यतोहि धातुस्वरेण अन्तोदात्तत्वेन शबकारेण एकादेशस्य अपि, एकादेश उदात्तेन उदात्तः इति उदात्तत्वे, तमित्यस्य अदुपदेशात् परलकारसार्वधातुकत्वेन अनुदात्तस्य, तत्र तम् इत्यत्र विद्यमानः अकारः तस्य अनुदात्तस्य उदात्तानुदात्तस्य स्वरितः इति स्वरितत्वम् इति बोध्यम्। एवं गोपायतम् इत्यत्र स्वरितत्वविधानमेव अत्र प्रयोजनं भवति इति। तदर्थं तदेव स्वरप्रकरणस्थानि सूत्राणि यदा पठिष्यन्ते ततः परम् इतोपि इदं रहस्यं स्फुटीभविष्यति। सम्यक् अग्रे कथयति, धातोरेकाचः इत्यतः धातोः इति अनुवृत्त्या धातोः इति विहितत्वात् आयप्रत्ययस्य आर्धधातुकत्वात् तत्कार्यं गुणादि भवति। तदाह पुगन्तेति गुणः, एवं खलु। धातोः इति धातोरेकाचो इत्यतः स्वीक्रियते खलु, तद् धातोः इति विहितत्वात्, नाम अयम् आय इति प्रत्ययः धातोः विहितः भवति इति कृत्वा आयप्रत्ययस्य आर्धधातुकत्वात्, नाम आयप्रत्ययः तिङ् नास्ति षित् नास्ति इति कृत्वा अस्य आर्धधातुकत्वं वर्तते, तत्कार्यं गुणादि भवति। नाम तत् आर्धधातुकं प्रत्ययं निमित्तीकृत्य पुगन्तलघुपदस्य च इत्यनेन गुणः भवति। गुप् इत्यत्र यः उकारः वर्तते तस्य उकारस्य स्थाने ओकारः भवति इति भावः। मूले उक्तं खलु पुगन्त इति गुणः, तर्हि किमायातं, गोप आय गोपाय इति लब्धं। सम्यक् कथयति अग्रे व्याख्यातः, ननु आयप्रत्ययान्तस्य भुवादिषु पाठः भावेन, नाम आयप्रत्ययान्तः गोपाय इति धातुः तु भुवादिषु न पठितः खलु, तत्र तु गुपूरक्षणे इति पठितः खलु। धातुत्वाभावात्, तर्हि धातुत्वमेव नास्ति खलु तस्य, धातुत्वं यदि नास्ति तर्हि कथयति कथमस्माल्लडादयः, तर्हि अस्माल्लडादयः लट् तस्य तिवादेशः इत्यादयः आदेशाः कथं वा स्युः इति उच्यते। इत्यत आह सनाद्यन्ता धातवः, नाम सूत्रमस्ति अग्रे, सनाद्यन्ता धातवः इत्यस्ति। सनाद्यन्ताः इति एकं पदं वर्तते, प्रथमाविभक्तेः बहुवचनान्तं भवति। धातवः इत्यपि धातु इति उकारान्तस्य प्रथमाविभक्तेः बहुवचनान्तत्वं भजते। सन् आदिः येषां ते सनादयः, सनादयः अन्ते येषां ते सनाद्यन्ताः, एवं विग्रहः कर्तव्यः। बहुव्रीहि गर्भबहुव्रीहि समासः अत्र भवति। सम्यक्। अस्तु, अत्र अनुवृत्तिविचारः, किञ्च सूत्रार्थः इत्यादिकं सर्वं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरतिमन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्य अस्य अस्माकं क्रमे 90तमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।